अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य पोलैंड देशस्य यात्राम् उद्दिश्य प्रस्थितः स्यात्। स्वीय समकक्षेण डोनाल्ड टस्क इत्यमुना समं कुर्यात् संवादम्। तत्र भारतीय समुदायमपि मेलिष्यति प्रधानमन्त्री। 45 वर्षानन्तरं भारतीय प्रधानमन्त्रिणः एषा प्रथमा पोलैंड यात्रा भविष्यति। कोलकाता आर्जीकर मेडिकल कॉलेज इति हिंसा प्रकरणे बृहत्तमं कार्याचरणम्। कार्यावधौ अनवधानता कारणेन सहायक आरक्षि निरीक्षकद्वयम् एकः च आरक्षकाधिकारी निलम्बिताः। प्रदर्शनं कुर्वन्तः चिकित्सकाः अद्य केन्द्रीयान्वेषणाभिकरण कार्यालयात् स्वास्थ्य मन्त्रालयीयं कार्यालयं यावत् कुर्युः प्रदर्शनम्। रक्षामन्त्री राजनाथ सिंहः अद्य संयुक्तराज्यामेरिकायाः 5 दिवसीयां यात्राम् उद्दिश्य गच्छेत्। द्वयोः देशयोः मध्ये रक्षा सहयोग सम्बन्ध दृढीकरणे भविष्यति विचारः। भारतस्य प्रथमं मानवरहितम् अन्तरिक्षाभियानं गगनयानमिति दिसम्बर मासे प्रक्षेपितं स्यात्। इसरो इति संघटन प्रमुखः डीडी न्यूज़ वाहिन्या समं साधिते विशेष संवादे गगनयान प्रगति विषये कृतवान् चर्चाम्। विदेशवार्तासु बांग्लादेशे शेख हसीना इत्येताम् अथ तदीय सहयोगिनः विरोधे हत्यापहरण सम्बद्धानि 9 प्रकरणानि पञ्जीकृतानि। शेख हसीना इत्येतां विरुध्य पूर्वमपि पञ्जीकृतानि अनेकानि प्रकरणानि। गाजा संघर्ष विरामम् उद्दिश्य मध्यस्थतायै कतरदेशं प्राप्तवान् संयुक्तराज्यामेरिकीयः विदेशमन्त्री ब्लिंकन इत्येषः। शान्तिसन्धि विषये भवेत् विचारः। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य पोलैंड देशस्य यात्रायै प्रस्थानं कुर्यात्। प्रधानमन्त्री एतस्मिन् कार्यक्रमे स्वीय समकक्षं डोनाल्ड टस्क इत्यमुं सम्मिल्य विविधविषयेषु चर्चां कुर्यात्। तत्र भारतीय समुदायेन सह अपि संवादस्य प्रधानमन्त्रिणः कार्यक्रमः आयोजितः अस्ति। अवधातव्यं यत् 45 वर्षाणाम् अनन्तरं तावत् कस्यापि भारतीय प्रधानमन्त्रिणः एषा प्रथमा पोलैंड देशीया यात्रा भवेत्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः च एषा यात्रा महत्वपूर्णा कथ्यमाना अस्ति। पोलैंड देशे वार्सा इत्यत्र प्राप्ते सति प्रधानमन्त्रिणः औपचारिकं स्वागतं भवेत्। रक्षामन्त्री राजनाथ सिंहः अद्य प्रभृति संयुक्तराज्यामेरिका देशस्य 5 दिवसीय यात्रायै प्रस्थानं कुर्यात्। एषा यात्रा रक्षाधिग्रहण परिषदि जातैः संशोधनैः सह भारत संयुक्तराज्यामेरिकयोः मिथः MQ-9B प्रीडेटर ड्रोल डील इत्येतदर्थं महत्वपूर्णा स्यात्। IPMDA इत्येतस्मिन् सन्दर्भे अपि तत्र संवादः भविष्यति। भारतीय रक्षामन्त्री राजनाथ सिंहः 23 दिनाङ्के संयुक्तराज्यामेरिकायाः पेण्टागन इत्यत्र स्वीय समकक्षेण लॉर्ड ऑस्टिन इत्यनेन सह वार्तां करिष्यति। देशयोः मिथः परस्परं रक्षा सहयोग संवर्धनाय तत्र चर्चा भवेत्। परस्परं सम्बन्धानां दृढीकरणमपि एतस्याः यात्रायाः उद्देश्यम् अस्ति। आगामी शुक्रवासरे आयोक्ष्यमाणम् अन्ताराष्ट्रियान्तरिक्ष दिवसम् उपलक्ष्य इसरो इति भारतीयान्तरिक्षानुसन्धान संघटनस्य अध्यक्षः डॉक्टर एस सोमनाथः विशिष्टे एकस्मिन् संवादक्रमे संसूचितवान् यत् एतद् दिनं निश्चयेन युवत्सु अन्तरिक्षविज्ञानक्षेत्रे प्रविधिक्षेत्रे रुचिं जनयिष्यति। अथ ऐषमः दिसम्बर मासे देशस्य प्रथमस्य मानवरहितस्य गगनयान इत्येतस्य प्रक्षेपणं भविष्यति इत्यपि असौ संसूचितवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गतदिने राष्ट्रपतिभवने आयोजिते एकस्मिन् समारोहे गतवर्षाय भूविज्ञानपुरस्कारान् प्रदत्तवती। एषः प्रतिष्ठितपुरस्कारः भूवैज्ञानिकेभ्यः प्रदत्तं गतः।
कार्यक्रमे केन्द्रीयः कृष्णांगार खनन मंत्री जी किशन रेड्डी अथ कृष्णांगार खनन राज्यमंत्री सतीश चंद्र दुबे इत्येषः अपि उपस्थितौ आस्ताम्। एतस्मिन् पुरस्कार कार्यक्रमे राष्ट्रपतिना कथितं यत् देशे यादृशः अपि परिष्कारः जायमानः अस्ति सः न केवलं आर्थिकविकासस्य समेधनार्थं जायमानः अस्ति प्रत्युत पर्यावरणं प्रति अपि एषः परिष्कारः महत्त्वपूर्णः अस्ति। शीर्षन्यायालयः निर्दिष्टवान् यत् आर्जीकर मेडिकल कॉलेज इति बलात्कार हत्या प्रकरणे पीडितायाः मृतचिकित्सिकायाः महिलायाः नाम छायाचित्रं सम्बद्धाः अन्ये अपि सन्दर्भाः समेभ्यः अपि सामाजिकसञ्जालपटलेभ्यः अपसारयन्तु इति। एतस्मिन् प्रकरणे पश्चिमबङ्गालस्य अधिवक्तारौ न्यायालये याचिकां प्रस्तुतवन्तौ आस्ताम्। प्रकरणे वादश्रवणावधौ न्यायालयेन कथितं यत् बलात्कार हत्या प्रकरणे पीडितायाः सञ्चारवाहिनीषु अभिज्ञानं शीर्षन्यायालयीय कार्याचरणस्य विरुद्धम् अस्ति। अत्रान्तरे कोलकाता दुष्कर्म हत्या प्रकरणे वादश्रवणावधौ शीर्षन्यायालयेन केन्द्रीयान्वेषणाभिकरणं निर्दिष्टं यत् तत् प्रकरणे गुरुवासरं यावत् अन्वीक्षणपरं प्रतिवेदनं प्रस्तुयात् इति। तावत् न्यायालयेन पश्चिमबङ्गाल प्रशासनमपि निर्दिष्टमस्ति यत् चिकित्सालये हिंसाचारमालक्ष्य 2 दिनाभ्यन्तरे एव प्रतिवेदनं प्रस्तुयात् इति। एतदतिरिच्य शीर्षन्यायालयस्य मुख्यन्यायाधीशेन 14 सदस्यीया एका विशेषसमितिः अपि संघटिता अस्ति या हि खलु चिकित्सालयेषु चिकित्सकानाम् अथ अन्येषामपि कार्यरतानां जनानां सुरक्षां निध्याय स्वीयं परामर्शं प्रकाशयिष्यति। अत्रान्तरे शीर्षन्यायालयेन चिकित्साः निवेदिताः सन्ति यत् ते कार्ये प्रत्यावर्तयन्तु। शीर्षन्यायालयेन राज्यारक्षिबलं निर्दिष्टमस्ति यत् तत् शान्तिपूर्णरीत्या प्रदर्शनं कुर्वतां विषये संवेदनानुगुणं कार्यं समाचरेत् इति। एतन्मध्ये चिकित्सकानां संघटनेन फोडा इत्यनेन निवेदितमस्ति यत् यावत् कोलकाता दुष्कर्म हत्या प्रकरणं लम्बितमस्ति तावत् केन्द्रीय सुरक्षाबलानि नैव अपसारितानि स्युः इति। नवदिल्ल्याः इंडिया हैबिटेट सेंटर इत्यत्र द नज इंस्टीट्यूट इति संस्थानपक्षतः आजीविका शिखरसम्मेलनस्य चर्चा 24 इत्येतस्य पञ्चमसंस्करणस्य समारम्भः अभवत्। 20तः 22 दिनाङ्कं यावत् प्रवर्तमाने एतस्मिन् कार्यक्रमे प्रशासनेन आपणेन अथ समाजस्य विकासे योगदानं कुर्वतः प्रथिताः जनाः सहभागितां कृतवन्तः। कार्यक्रमस्य उद्घाटनसत्रे कृषकाः व्यावसायिक कौशल महिला शक्तीकरण आंकिकीय भारतस्य विकास सूचना क्रान्तेः लाभ वित्तकोश व्यवस्था सन्निभेषु गंभीरेषु प्रकरणेषु चर्चा समाचरिता। कार्यक्रमे G20 इत्येतस्य शेरपाः अमिताभ कान्तः, राष्ट्रीय स्वास्थ्य प्राधिकरणस्य पूर्वः कार्यकारी प्रमुखः डॉक्टर RS शर्मा, श्रम कल्याण मन्त्रालयस्य पूर्वसचिवा आरती आहूजा अथ वरिष्ठः पत्रकारः शेखरः गुप्ता इत्येषः उपस्थिताः आसन्। संस्कृतस्य महत्त्वं ख्यापयितुं प्रतिवर्षं सम्पूर्णे अपि विश्वे संस्कृतसप्ताहः संस्कृतदिवसः च समाचर्यते। अत्रान्तरे विद्यालयेषु महाविद्यालयेषु विभिन्नेषु संस्थानेषु अपि अनेके कार्यक्रमाः आयोज्यन्ते। अत्रैव क्रमे लखनऊ नगरस्य गोमती नगरस्थे सेठ MR जयपुरिया विद्यालये अपि संस्कृतदिवसावसरम् उपलक्ष्य कार्यक्रमः आयोजितः गतः, यत्र विद्यालयस्य लघु छात्राः महता उत्साहेन चित्ताकर्षकान् नाटक गीत आकर्षक वार्ता गीतागायन मंत्रोच्चारण सन्निभान् संस्कृत कार्यक्रमान् प्रदर्शितवन्तः। अभिनन्दनं वन्दनं स्वागतं च करोमि। अहं प्रश्नं पृच्छामि, कति अङ्गुल्याः भवन्ति? 5 अङ्गुल्याः भवन्ति। साधु, अस्तु, तासां नामानि वदन्तु। अंगुष्ठा, तर्जनी, मध्यमा, अनामिका, कनिष्ठिका।
संस्कृतसप्ताहावसरे देशस्य विभिन्नेषु विश्वविद्यालयेषु किं वा विद्यालयेषु कार्यक्रमाः प्रवर्तमानाः सन्ति। एतस्मिन्नेव क्रमे दिल्ल्यां कालकाजी इत्यत्र स्थिते रामकृष्ण सरस्वती विद्यानिकेतन इत्याख्ये विद्यालये अपि संस्कृतसप्ताहावसरे समारोहकार्यक्रमः समायोजितः गतः। एतस्मिन् कार्यक्रमे अतिथिरूपेण दूरदर्शनसमाचारस्य निदेशकः अंशुमान् मिश्रः, NCERT इति राष्ट्रियशैक्षणिकानुसन्धानपरिषदः संस्कृतविभागीयः सहायकाचार्यः डॉक्टर देवकी नन्दनः च उपस्थितौ आस्ताम्। एतस्मिन् आयोजने बालाः संस्कृतेन विविधाः सङ्गीतमयप्रस्तुतीः कृतवन्तः। विद्यालयस्य च विविधविभागीयाः शिक्षकाः अपि संस्कृतगीतं गीतवन्तः। अत्रावसरे संस्कृतप्रदर्शिनी अपि प्रदर्शितं गता, यत्र विविधवस्तूनां संस्कृतनाम्नः विवरणं दृष्टिङ्गतम्। कार्यक्रमे अतिथिरूपेण प्राप्तः दूरदर्शनसमाचारस्य निदेशकः अंशुमान् मिश्रः स्वीये उद्बोधने बालान् उद्दिश्य संस्कृतमाहात्म्यं प्रतिपादितवान्, अथ पत्रकारिताक्षेत्रं संस्कृतसेवायै उत्कृष्टं संसूचितवान्। मीडिया के क्षेत्र में जाते हैं तो मेरा ये मानना है कि ये बहुत ही सशक्त माध्यम और सबसे अच्छा माध्यम है संस्कृत की सेवा करने का और संस्कृत को देश के जन जन तक कोने कोने तक पहुंचाने का। संस्कृत भाषा का अध्ययन और इसका प्रचार प्रसार हमारा कर्तव्य है और इसे जीवित रखना हमारी सांस्कृतिक धरोहर को सहेजने के समान है। विद्यालयस्य प्रधानाचार्यः अशोककुमार मित्तलः संस्कृतकार्यक्रमस्य एतस्य उद्देश्यं संसूचितवान्। संस्कृत सबसे प्राचीन भाषा है और हमारे जितने भी वेद हैं, उपनिषद हैं, उनकी भाषा है। तो इसी के प्रचार प्रसार के लिए हमने संस्कृत सप्ताह का आयोजन किया है, जिसमें विभिन्न प्रकार की गतिविधियों को रखा है। इसके निमित्त हमने एक टी-शर्ट वगैरह पर बच्चों से पेंटिंग करवाई है, रुमाल पर बच्चों ने पेंटिंग किया है, कुछ सूक्तियां भी लिखी हैं, वस्तुओं की प्रदर्शनी बच्चों ने लगाई है। एतस्य कार्यक्रमस्य आकर्षणकेन्द्रम् अवर्तत महिषासुरमर्दिनी स्तोत्रे बालानां दिव्या नृत्यप्रस्तुतिः। अवलोकयन्तु एतस्याः एव प्रस्तुतेः अंशम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।